सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वाकशमन्निदं विस्मयसमुपस्थितम् अनादिजुष्टम् अस्वर्ग्यम् अकीर्ति कर्म अर्जुन। क्लैब्यं मास्मगमापात् नैतत्त्वयुपपद्यते शूद्रं हृदयं दौर्बल्यं त्यक्त्वोत्तिष्ठित परन्तप कार्पण्यदोषोपहतं स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेता यस्य निश्चितं ब्रूहि तन्मे शिष्यस्ते अहं त्वां